सूर्यलक्ष्मी नमः देववस्य भूतवस्य लोकवस्य राजवस्य जनवस्य कुशवस्य श्रीवस्य पुत्रसम्पत्वस्य नागलोकतिलुण्डागिर सर्वजीव प्राणिगळु अस्माकं कुटुम्बवसमागवस्य ओम स्वाहा हरिः ओम ह्रीं ऐं ह्रीं नमः ह्रं ह्रीं सर्वलक्ष्मी नमः मं सं रं वीरलक्ष्मी नमः ओम हम सर्वभाग्यलक्ष्मी नमः नवं अवं नरवताय सूर्यलक्ष्मी नमः देववस्य भूतवस्य लोकवस्य राजवस्य जनवस्य कुशवस्य श्रीवस्य पुत्रसम्पत्वस्य नागलोकतिलुण्डागिर सर्वजीव प्राणिगळु कुटुम्बवसमागवस्य ओम स्वाहा हरिः ओम ह्रीं ऐं ह्रीं सर्वलक्ष्मी नमः ह्रं ह्रीं स्वर्णलक्ष्मी नमः वं सं रं ह्रीं वीरलक्ष्मी नमः ओम हम सर्वभाग्यलक्ष्मी नमः नवं अवं नरवताय सूर्यलक्ष्मी नमः देववस्य भूतवस्य लोकवस्य राजवस्य जनवस्य कुशवस्य श्रीवस्य पुत्रसम्पत्वस्य नागलोकतिलुण्डागिर सर्वजीव प्राणिगळु कुटुम्बवसमागवस्य ओम स्वाहा वीरलक्ष्मी नमः ओम हम सर्वभाग्यलक्ष्मी नमः नवं अवं नरवताय सूर्यलक्ष्मी नमः देववस्य भूतवस्य लोकवस्य राजवस्य जनवस्य कुशवस्य श्रीवस्य पुत्रसम्पत्वस्य नागलोकतिलुण्डागिर सर्वजीव प्राणिगळु कुटुम्बवसमागवस्य ओम स्वाहा हरिः ओम ह्रीं ऐं ह्रीं सर्वलक्ष्मी नमः ह्रं ह्रीं स्वर्णलक्ष्मी नमः वं सं रं ह्रीं वीरलक्ष्मी नमः ओम सं सर्वभाग्यलक्ष्मी नमः नवं अवं नरवताय सूर्यलक्ष्मी नमः देववस्य भूतवस्य लोकवस्य जनवस्य कुशवस्य श्रीवस्य पुत्रसम्पत्वस्य नागलोकतिलुण्डागिर सर्वजीव प्राणिगळु कुटुम्बवसमागवस्य ओम स्वाहा हरिः ओम ह्रीं ऐं ह्रीं सर्वलक्ष्मी नमः ह्रं ह्रीं सर्वलक्ष्मी नमः वं सं रं ह्रीं वीरलक्ष्मी नमः ओम सर्वभाग्यलक्ष्मी नमः नवं अवं नरवताय सूर्यलक्ष्मी नमः देववस्य भूतवस्य लोकवस्य राजवस्य जनवस्य कुशवस्य श्रीवस्य पुत्रसम्पत्वस्य नागलोकतिलुण्डागिर सर्वजीव प्राणिगळु कुटुम्बवसमागवस्य ओम स्वाहा हरिः ओम ह्रीं ऐं ह्रीं सर्वलक्ष्मी नमः ह्रं ह्रीं स्वर्णलक्ष्मी नमः वं सं रं ह्रीं वीरलक्ष्मी नमः ओम हम सर्वभाग्यलक्ष्मी नमः नवं अवं नरवताय धियो यो न प्रचोदयात् ఏమన్నా